प्रागेवाचार्यपुत्रा हृदि निशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या माधुरूप्या सुदलभुवि बलिं प्राप्य तेनार्पितां त्वम् दादुःशाबादिरण्यान्निदकशिबु भवान् शौरिजान् कंसबध्नानानीयैनान् प्रदर्श्य स्वपदमनयदा पूर्वपुत्रान् मरीचे प्राक् एव आचार्यपुत्र आहृदि निशमनया स्वीयषड् सूनवीक्षाम् काङ्क्षन्त्या माधुरुक्त्या सुदलभुवि बलिं प्राप्य तेन अर्पितान् तेनार्पितां प्रागेवाचार्यपुत्रा हृदि निशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या माधुरूप्या सुदलभुवि बलिं प्राप्य तेनार्पितां त्वम् श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्राविद तापसै समेता श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपद त्वम् अनुग्रहीतु कामः मिथिलां प्राविद तापसैः समेतः गच्छन्ति मूर्तिरुभयोर्युगपन्निकेतमेघेन भूरि विभवैर्विहितोपचारा अन्येन तद्धिनभृदैश्च फलौधनाद्यैस्तुल्यं प्रसेदित ददादज मुक्तिमाभ्यां गच्छन् द्विमूर्तिः उभयोः युगपद निकेतम् एकेन भूरिविभवैः विहित उपचारः गच्छन्ति मूर्तिरुभयोर्युगपन्निकेतमेघेन भूरिविभवैर्विहितोपचारा अन्येन तद् दिनभृदैः च फल ओदनाद्यैः तुल्यं प्रसेद इद ददाद च मुक्तिम् आभ्याम् अन्येन तद्दिनभृदैश्च फलौदनाद्यैस्तुल्यं प्रसेदित ददाद च मुक्तिमाभ्याम् भूयो दद्वारवत्यां द्विजतनयमृदिं तत्प्रलाभानपि त्वं को वा दैवं निरुन्द्यादिति किल कथयन् विश्ववोडाप्यसोडा जिष्णोर्गर्वं विनेदो त्वयि मनुजधिया कुण्डितां चास्य बुद्धिं तत्त्वारूढां विदातुं परमतमपदप्रेक्षणेनेति मन्ये भूयः अद द्वारवत्यां द्विजतनयमृदिं तत्प्रलाभान् अभित्वं भूयो दद्वारवत्यां द्विजतनयमृदिं तत्प्रलाभान् अभित्वं कः वा दैवं निरुन्द्याद् इति
किल कथयन् विश्ववोडा अपि असोडाः को वा दैवं निरुन्द्यादिति किल कथयन् विश्ववोडाप्यसोडा जिष्णोः गर्वं विनेतुं तु अयि त्वयि मनुजधिया कुण्डिदां च अस्य बुद्धिं चास्य बुद्धिं जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्डिदां चास्य बुद्धिं तत्त्वारूढां विदातुं परमतमपदप्रेक्षणेन इति मन्ये तत्त्वारूढां विदातुं परमतमपदप्रेक्षणेनेति मन्ये नष्टा अष्टास्य पुत्रा पुनरपि तव तूपेक्षया कष्टवादा स्पष्टो जातो जनानामद तदवसरे द्वारकामारपार्थ मैत्र्या तत्रोषिदोऽसौ नवमसुतमृदौ विप्रवर्यप्ररोदम् श्रुत्वा चक्रे प्रतिज्ञामनुपहृतसुत सन्निवेच्ये कृशानुम् नष्टा अष्ट अस्य पुत्राः पुनः अपि तव तु उपेक्षया कष्टवादः नष्टा अष्टास्य पुत्रा पुनरपि तव धूपेक्षया कष्टवादा स्पष्टः जातः जनानामद तद् अवसरे द्वारकाम् आरपार्थः स्पष्टो जातो जनानामद तदवसरे द्वारकामारपार्थ मैत्र्या तत्रोषितः असौ नवमसुतमृदौ विप्रवर्यप्ररोदम् मैत्र्या तत्रोषितोऽसौ नवमसुतमृदौ विप्रवर्यप्ररोदम् श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेच्ये कृशानुम् श्रुत्वा चक्रे प्रतिज्ञामनुपहृतसुत सन्निवेच्ये कृशानुम् माने सत्त्वामभृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्दानसूदिगेऽहम् पुनरपि सहसा दृष्टनष्टे कुमारे याम्यामैन्द्रीं तदान्या सुरवरनगरीर्विद्यया साध्य सद्यो मेघोद्योगपदिष्यन् हुदभुजि भवदा सस्मिदं वारिदोऽबोध मानी सह त्वाम् अभृष्ट्वा द्विजनिलयगतः बाणजालैः महा अस्त्रैः मानी सत्त्वामभृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्दानः सूदिगेऽहं पुनः अपि सहसा दृष्टनष्टे कुमारे रुन्दानः सूदिगेऽहं पुनरपि सहसा दृष्टनष्टे कुमारे याम्याम् ऐन्द्रीं तदा अन्याः सुरवरनगरीः विद्यया आसाद्य सद्यः याम्यामैन्द्रीं तदान्या
सुरवरनगरीर्विद्यया साद्य सद्यो मेघ उद्योगः मेघोद्योगः पदिष्यन् हुदभुजि भवदा सस्मिदं वारिदः अभूत् मेघोद्योगपदिष्यन् हुदभुजि भवदा सस्मिदं वारिदोऽभूत् सार्धं तेन प्रदीजे दिशमदिजविनास्यन्दनेनाभियादो लोगालोकं व्यदीदस्तिमिरभरमदो चक्रदाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमदविजयं पश्येदि वारा पारे त्वं प्राददर्श किमभिः तमसां दूरदूरं पदं ते सार्धं तेन प्रदीजे दिशम् अधिजविना दिशम् अधिजविना स्यन्दनेन अभियादः सार्धं तेन प्रदीजे दिशमधिजविना स्यन्दनेनाभियादो लोगालोकं व्यदीदः तिमिरभरम् अधः चक्रदाम्ना निरुन्धन् लोगालोकं व्यदीदस्तिमिरभरमदो चक्रदाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमदविजयं पश्य इति वारां चक्रां शुक्लिष्टदृष्टिं स्थितमदविजयं पश्येदि वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते पारे त्वं प्राददर्श किमपि हि तमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गादिभशयनतले दिव्यभूषायुधाद्यैरावीदं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणामेकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसगसहितो नेमिदक्षेमरूपम् तत्र आसीनं भुजङ्ग अधिपशयनतले दिव्यभूष आयुध आद्यैः आवीदं पीतचेलं प्रतिनव जलदश्यामलं श्रीमदङ्गम् तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैरावीदं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनाम् ईशितारं परमिह तिसृणाम् एकम् अर्थं श्रुतीनां त्वाम् एव त्वं परात्मन् प्रियसगसहितः नेमिद क्षेमरूपम् मूर्तीनामीशितारं परमिह तिसृणामेकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसगसहितो नेमिदक्षेमरूपम्
युवामामेव द्वावदिकविवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेदं द्रागेतानिधि खलु विदीर्णान् पुनरमून् द्विजायादायादा प्रणुदमहिमा पाण्डुजनुषा युवां माम् एव द्वौ अधिकविवृत अन्तर्हिततया युवामामेव द्वावधिकविवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयम् अहम् अहर्षं द्विजसुतान् विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेदं द्राक् एतान् इति गलु द्राकेदानिति गलु वितीर्णान् पुनः अमून् पुनरमून् नयेदं द्रागेदानिधि खलु विदीर्णान् पुनरमून् द्विजाय आदाय अदाः द्विजायादायादा प्रणुदमहिमा पाण्डुजनुषा द्विजायादायादा प्रणुदमहिमा पाण्डुजनुषा एवं नानाविहारैर्जगदभिरमयन् वृष्णिवंशं प्रभोष्णन् नीजानो यज्ञभेदैरधुलविहृदिभिः प्रीणयन्नेन नेत्रा भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णा पूर्णं ब्रह्मैव साक्षाद्यदुषु मनुजदा रूषितस्त्वं व्यलासि एवं नानाविहारैः जगद् अभिरमयन् वृष्णिवंशं प्रभोष्णन् ईजानः यज्ञभेदैः अदुलविहृदिभिः प्रीणयन् येन नेत्राः एवं नानाविहारैर्जगदभिरमयन् वृष्णिवंशं प्रभोष्णन् नीजानो यज्ञभेदैरदुलविहृदिभिः प्रीणयन्नेन नेत्रा भूभारक्षेपदम्भाद् पदकमलजुषां मोक्षणाय अवतीर्णः पूर्णं ब्रह्म एव ब्रह्मैव साक्षाद्यदुषु मनुजदा रूषितः त्वं व्यलासीः भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णा पूर्णं ब्रह्मैव साक्षाद्यदुषु मनुजदारूषितस्त्वं व्यलासि प्रायेण द्वारवत्यामवृदधयितदा नारदस्त्वद्रसार्द्रस्तस्मालेब कदाचित् खलु सुहृदनिधिस्तोत्पिता तत्त्वबोधम् भक्तानामग्रयाये स जगलु मदिमानुद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्याम् प्रायेण द्वारवत्याम् आवृददयि तदा नारदः त्वद् रस आर्द्रः
रसार्द्रः नारदस्त्वद्रसार्द्र तस्माद् लेबे कदाचिद् गलु सुहृदनिधिः त्वद् पिता तत्त्वबोधं प्रायेण द्वारवत्यामवृदधयि तदा नारदस्त्वद्रसार्द्रस्तस्मालेबे कदाचित् गलु सुहृदनिधे स्तोत्पिता तत्त्वबोधम् भक्तानाम् अग्रयायी सह च गलु मदिमान् उद्धवः त्वत्तः एव प्राप्तः विज्ञानसारं सः किल जनहिताय अधुना आस्ते बदर्याम् भक्तानामग्रयाये स जगलु मदिमानुद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैरश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताममृतपदमगु सर्वदः सर्वलोका सत्वं विश्वार्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूया सः अयं कृष्ण अवतारः जयति तव विभो यत्र सौहार्दभीति स्नेह द्वेष अनुराग प्रभृतिभिः अतुलैः आश्रमैः योगभेदैः सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैरश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदम् अगुः सर्वतः सर्वलोकाः सः त्वं विश्व आर्तिशान्त्यै विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः आर्तिं तीर्त्वा समस्ताममृतपदमगो सर्वदा सर्वलोका सत्वं विश्वार्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूया।